दशमस्कन्धः अथ चतुरशीतितमोऽध्यायः 84th chapter from श्लोका 56. ऋत्विक्सुरगणान् नृभूतपितृचारणान् तमनुज्ञाप्य शंसन्तः प्रगयुक्रतुम् द्रोणुजः पार्था भीष्मो द्रोणः पृथायमौ नारदो भगवान् व्यासः सुहृत् सम्बन्धि बान्धवाः वन्दोन् परिष्वज्य यदून् सौहृदात् क्लिन्न चेतसः विरह कृच्छ्रेण स्वदेशांश्चापरे जनाः सह गोपालैः बृहत्या पूजयार्चितः राम उग्रसेनाद्यैः बन्धुवत्सलः वसुदेवः अञ्जसोत्तीर्य मनोरथमहार्णवम् प्रीतमनानन्दमाहकरे स्पृशन् वसुदेव उवाच भ्रातरीशकृतः पाशो नृणां यस्येह संगितः त्यजमहं मन्ये शूराणामपि योगिनाम्
यदि कल्पेयं यत्कृताज्ञेषु सत्तमैः मैत्यर्पिता फलावापि न निवर्तेत कर्हिचित् रागकल्पाच्च कुशलं भ्रातर्भो नाचरामहि अधुना श्रीमदान्धाक्षा न पश्यामः पुरःसतः राज्यश्रीरभूत्पुंसः श्रेयस्कामस्य मानद गगनानुत बन्धून् वा न पश्यति ययान्धदृक् सुक उवाच एवं तौ हृदशैस्तिल्य चित्त आनकदुन्दुभिः तत्कृता मैत्रीं स्मरन् अश्रुविलोचनः सख्युः प्रियकृते प्रेम्णा गोविन्द रामयोः अभ्यस्व इति मासान् स्त्रीन् यदुभिर्मानितो वसत् रक्तामै पूर्यमानः सव्रजः सह बान्धवः पर्वाभ्याभरणक्षौमनानानर्घ्यपरिच्छदैः वसुदेव उग्रसेनाभ्याम् कृष्णोद्धवबलादिभिः दत्तमादाय पारिबर्हम् यापितो यदुबिल्ययौ
गोपाश्च गोप्यश्च गोविन्द चरणाम्बुजे मनश्चित्तं पुनर्हर्तुम् पञ्च मथुरां ययुः वन्दतः प्रतियातीषु कृष्णय कृष्णदेवताः प्रावृषमासन्नाम् ययोद्वारवतीं पुनः कथयाञ्चक्रुः महोत्सवम् तीर्थयात्रायाम् दर्शनादिकम् श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे तीर्थयात्रानुवर्णनं नाम 84तमोऽध्यायः। उत्तरार्धे तीर्थयात्रानुवर्णनं नाम